संस्कृतवैभवं वीक्षकाणां स्वागतं। नमो नमः मित्राणि। 2022 हरियाणाराज्यस्य पानिपट् प्रान्ते संस्कृतभारत्याः अखिलभारतगोष्ठी आसीत्। अस्मिन् सन्दर्भे वयं देहलीनगरं प्राप्तवन्तः। देहल्यां सर्वे कार्यकर्तारः आन्ध्रप्रदेशीयाः मिलितवन्तः। अहं ताण्ड्र शिवकुमारः, देवेन्द्रगुप्ता महोदय, वयं सर्वे मिलितवन्तः। एवं भगिन्यः अपि आगतवत्यः। सर्वे एकत्र वयं मिलितवन्तः। अल्पाहारशालां प्रति गतवन्तः। तत्र वन्दना भगिनी अल्पाहारम् आनीतवती, सर्वेषां कृते दत्तवती। एवं ततः वयं हरियाणा गन्तुं लोकयानस्य कृते निरीक्षणं कृतवन्तः। तस्मिन् समये देहली कार्यकर्तारः अपि मिलितवन्तः। वयं सर्वे मिलित्वा छायाचित्रं स्वीकृतवन्तः। एवं प्रस्थितवन्तः वयं सर्वे। गिरिहरनाथ बाबू महोदय, पेन्नमनेनि भवानी महोदय, एवं सर्वे वयं मिलितवन्तः। एवं रामचन्द्रमहोदय, कोवूरु रामचन्द्रमहोदय अपि आगतवान्। एवं सर्वे वयं मिलित्वा हरियाणा गन्तुं, पानिपट्टु गन्तुं सिद्धाः स्मः। वयं किञ्चित् निरीक्षणानन्तरं लोकयानम् आगतं। वयं सर्वे एकस्मिन् लोकयाने उपविश्य हरियाणा पानिपट्टु प्रान्तं प्रति गतवन्तः। तत्रैव गोष्ठी आसीत्। एवं वर्गस्थानं प्रति वयं गतवन्तः। अखिलभारतकार्यकर्तारः सर्वे वयम् एकत्र मिलितवन्तः। अल्पाहारार्थं वयम् अत्र आगतवन्तः। किं करोति? इदानीं वयं पानिपत्तु प्रान्ते स्मः। अखिलभारतगोष्ठ्यां स्मः। अल्पाहारार्थं पङ्क्तौ स्थितवन्तः। अत्र खाद्यानि दत्तवन्तः। प्रायः उपसहस्रं जनाः अत्र विभिन्नप्रान्तेभ्यः आभारतात् समागताः। पश्यतु, मम मधुरम् एषः स्वीकरोति। एवं भवति अत्र दीयते। पश्यतु, अत्र इतोपि बहु अन्यायं प्रचलति। तेलङ्गाना जनानां कृते सम्पूर्णं यच्छन्ति जिलेबी, अस्माकम् आन्ध्रप्रदेशजनानां कृते मुक्कलु यच्छन्ति। पश्यतु, खण्डखण्डान् कृत्वा यच्छन्ति। पश्यतु, दर्शयामि। इदानीमपि पश्यतु। पश्यतु, तर्हि आन्ध्रजनानां कृते बहु किं खाद्यानि दत्तानि, अस्माकं कृते एतादृशानि दत्तानि। एव अधिकं कालतः सन्ति। एवं रूपेण बहु आनन्देन वयं सर्वे दिनत्रयं यापितवन्तः। काश्मीर्तः कन्याकुमारीपर्यन्तं भारतदेशे ये संस्कृतज्ञाः सन्ति ते सर्वे अत्र आगतवन्तः। बहु आनन्देन वयं दिनत्रयं तत्र स्थितवन्तः। गोष्ठी अपि बहु सम्यक् आसीत्। उत्तमतया ते प्रेरणां दत्वा अस्माकं मार्गनिर्देशं कृतवन्तः। एवं पश्यन्तु, अत्र अस्माकं कार्यदर्शिमहोदयः रामकुमार महोदय अस्माकं कृते एकैकस्य कृते एकैकं स्यूतं दत्तवान् महोदय। स्यूतानि सर्वाणि हस्ते गृहीत्वा एकैकस्य समीपम् आगत्य सर्वेषां कृते स्यूताः दत्तवान्। प्रातः अल्पाहारं सर्वेषां कृते जिलेबी दत्तवन्तः। वयं मधुरं सम्यक् खादितवन्तः। ततः वयं समावेशमन्दिरं प्रति आगतवन्तः। तत्र यत्र गोष्ठी प्रचलति तत्र आगतवन्तः। समावेशानन्तरं पुनः मध्याह्ने भोजनार्थं भोजनशालां प्रति गतवन्तः। तत्र वयं मिलित्वा उपविश्य भोजनं कृतवन्तः। मम पार्श्वे ताण्ड्र शिवकुमारः, एवं वामतः पलासकोटेश्वरराव् महोदय आगतवान्। सः उपविष्टवान्। एवं पश्यन्तु, वयं मिलित्वा भोजनं खादितवन्तः। अनन्तरं पुनः मध्याह्ने वयं समावेशमन्दिरं प्रति गतवन्तः। तत्र उत्तमतया समावेशम् आसीत्। एवं अनन्तरं संस्कृतभारती, पश्यन्तु, आडिटोरियम् अस्ति। बहु बृहत् आडिटोरियम् अस्ति। एवं विविधप्रान्तेभ्यः आगतवन्तः संस्कृतज्ञानां वयं मेलितवन्तः। प्रकोष्ठाः पश्यन्तु, अस्माकं कृते दत्तवन्तः प्रकोष्ठाः अत्र सन्ति। पश्यन्तु, अस्माकं चन्द्रशेखर महोदय अपि मिलितवान्। तत्र वयं मिलित्वा प्रकोष्ठं प्रति गतवन्तः। एवं
बहु आनन्देन वयं कालं यापितवन्तः। पश्यन्तु आडिटोरियं मध्ये जनाः कथम् उपविष्टवन्तः। एतादृश बृहत् चलनचित्रमन्दिरसदृशः प्रकोष्ठाः बहूनि सन्ति। बहु बृहत् अस्ति, विशालमस्ति तत् भवनं। एवं वयं दोर्बलप्रभाकरशर्ममहोदयमपि मिलितवन्तः। मिलित्वा अहं शिवकुमारः, शिवरामकृष्णः सर्वे मिलित्वा छायाचित्रं स्वीकृतवन्तः। पश्यन्तु, अस्माकं पृष्ठतः रमणमूर्तिमहोदय अपि उपविष्टवान्। एवं किमपि भाषणं कुर्वन् अस्ति महोदय। सर्वे संस्कृतज्ञाः ज्येष्ठैः सह चित्रं स्वीकर्तुम् उत्सुकाः सन्ति। एवम् अस्माकं तेलङ्गाणाकार्यकर्ता सञ्जयः मम मित्रं मिलितवान्। एवं सर्वे मिलित्वा एकत्र स्थित्वा चित्रं स्वीकृतवन्तः। चित्रे पश्यन्तु, गीता भगिनी अस्ति चीरालतः, एवं गुण्टूरुतः उमा भगिनी अस्ति, एवं तुनितः रामकुमार महोदय अपि आगतवान्। एवं सर्वे मिलित्वा शिरीष देव पूजारी महोदयेन सह वयं चित्रं स्वीकृतवन्तः। रामकुमार महोदय अहमपि स्वीकृतवन्तः। पश्यन्तु, अत्र अस्सां संस्कृतविश्वविद्यालयकुलपतिः कुलपतिमहोदयः अपि अत्र अस्ति चित्रे। प्रह्लाद जोशी महोदय पूर्वं राष्ट्रीयसंस्कृतविद्यापीठं तिरुपतौ डीन् रूपेण कार्यं कृतवान्। इदानीम् अस्सां मध्ये स्यात् कुलपतिरूपेण कार्यं करोति। एवं प्रभाकरशर्ममहोदय सर्वत्र ऋषिपुङ्गवः इव दृश्यते। अस्माकं गुरुमहोदय प्रभाकरशर्ममहोदय समावेशे उपविष्टः अस्ति। एवं बहु आनन्देन वयं सर्वे एकत्र मिलितवन्तः। अखिलभारतगोष्ठी कारणेन वयं हरियाणाप्रान्तं दृष्टवन्तः। तत्र अधिकतया जैनमन्दिराणि एवं सिक्खुजनानां मन्दिराणि अपि भवन्ति। पश्यन्तु, काशीतः सञ्जीव महोदय अपि आगतवान्। एवं अस्माकं गोष्ठी बहु सम्यक् आसीत्। अखिलभारतगोष्ठीं समाप्य वयं ततः कुरुक्षेत्रं गतवन्तः। वयं सर्वे मिलित्वा लोकयानेन तत्र कुरुक्षेत्रं प्रति गतवन्तः। तत्र संस्कृतभारती जनाः एव ते सर्वं वासवसति भोजनवसति सर्वं कल्पितवन्तः। कुरुक्षेत्रे वयं किं किं दृष्टवन्तः इति वयम् अन्य वीडियो मध्ये अहं वदिष्यामि। सर्वेभ्यः धन्यवादाः।